अथैकोनत्रिंशः सर्गः। शुकेन तु समादिष्टान् दृष्ट्वा सहरियूथपान् लक्ष्मणम् च महावीर्यम् भुजम् रामस्य दक्षिणम् समीपस्थम् च रामस्य भ्रातरम् च विभीषणम् सर्ववानरराजम् च सुग्रीवम् भीमविक्रमम् अङ्गदम् चापि बलिनम् वज्रहस्तात्मजात्मजम् हनूमन्तम् च विक्रान्तम् जाम्बवन्तम् च दुर्जयम् सुषेणम् कुमुदम् नीलम् नलम् च प्रभगर्षभम् गजम् गवाक्षम् शरभम् मैन्दम् च द्विविधम् तथा किञ्चिदाविघ्नहृदयो जातक्रोधश्च रावणः भर्त्सयामास तौ वीरौ कथान्ते शुकसारणौ अधोमुखौ तौ प्रणतावब्रवीच्छुकसारणौ रोषगद्गदया वाचा संरब्धम् परुषम् तथा न तावत्सदृशम् नाम सचिवैरुपजीविभिः विप्रियम् नृपतेर्वक्तुम् निग्रहे प्रग्रहे प्रभोः रिपूणाम् प्रतिकूलानाम् युद्धार्थमभिवर्तताम् उभाभ्याम् सदृशम् नाम वक्तुमप्रस्तवेस्तवम् आचार्या गुरवो वृद्धा वृथा वाम् पर्युपासिताः सारम् यद्राजशास्त्राणामनुजीव्यम् न गृह्यते गृहीतो वा न विज्ञातो भारो ज्ञानस्य वाह्यते ईदृशैः सचिवैर्युक्तो मूर्खैर्दिष्ट्या धराम्यहम् किम् नु मृत्योर्भयम् नास्ति माम् वक्तुम् परुषम् वचः यस्य मेषा सतो जिह्वा प्रयच्छति शुभाशुभम् अप्येव दहनम् स्पृष्ट्वा वने तिष्ठन्ति पादपाः राजदण्डपरामृष्टास्तिष्ठन्ते नापराधिनः हन्यामहन्त्विमौ पापौ शत्रुपक्षप्रशंसिनौ यदि पूर्वोपकारैर्मे क्रोधो न मृदुताम् व्रजेत् अपध्वंसतनश्यध्वम् सन्निकर्षादितो मम न हि वाम् हन्तुमिच्छामि स्मराम्युपकृतानि वाम् हतावेव कृतघ्नौ द्वौ मयि स्नेहपराङ्मुखौ एवमुक्तौ तु सव्रीडौ तौ दृष्ट्वा शुकसारणौ रावणम् जयशब्देन प्रतिनन्द्याभिनिःसृतौ अब्रवीच्च दशग्रीवः समीपस्थम् महोदरम् उपस्थापय मे शीघ्रम् चारानिति निशाचरः महोदरस्तथोक्तस्तु शीघ्रमाज्ञापयच्चरान् ततश्चाराः सन्त्वरिताः प्राप्ताः पार्थिवशासनात् उपस्थिताः प्राञ्जलयो वर्धयित्वा जयाशिषः तानब्रवीत्ततो वाक्यम् रावणो राक्षसाधिपः चारान् प्रत्यायिकान् शूरान् धीरान् विगतसाध्वसान् इतो गच्छत रामस्य व्यवसायम् परीक्षितुम् मन्त्रेष्वभ्यन्तरायेस्य प्रीत्या तेन समागताः कथम् स्वपिति जागर्ति किमद्य च करिष्यति विज्ञाय निपुणम् सर्वमागन्तव्यमशेषतः चारेण विदितः शत्रुः पण्डितैर्वसुधाधिपैः युद्धे स्वल्पेन यत्नेन समासाद्य निरस्यते चारास्तु ते तथेत्युक्त्वा प्रहृष्टा राक्षसेश्वरम् शार्दूलमग्रतः कृत्वा ततश्चक्रुः प्रदक्षिणम् ततस्तम् तु महात्मानम् चारा राक्षससत्तमम् कृत्वा प्रदक्षिणम् जग्मुर्यत्र रामः स लक्ष्मणः ते सुवेलस्य शैलस्य समीपे रामलक्ष्मणौ प्रच्छन्नाददृशुर्गत्वा स सुग्रीवविभीषणौ प्रेक्षमाणाश्च मून्ताम् च बभूवुर्भयविह्वलाः ते तु धर्मात्मना दृष्टा राक्षसेन्द्रेण राक्षसाः विभीषणेन तत्रस्था निगृहीता यदृच्छया शार्दूलोऽग्राहितस्त्वेकः पापोऽयमिति राक्षसः मोचितः सोऽपि रामेण वध्यमानः प्लवङ्गमैः आनृशंस्येन रामेण मोचिता राक्षसाः परे वानरैरर्दितास्ते तु विक्रान्तैर्लघुविक्रमैः पुनर्लङ्कामनुप्राप्ताः श्वसन्तो नष्टचेतसः ततो दशग्रीवमुपस्थितास्ते चारा बहिर्नित्यचरा निशाचराः गिरेः सुवेलस्य समीपवासिनम् न्यवेदयन् रामबलम् महाबलाः
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 29 सर्गः।